हरि ओम सर्वेभ्यो मम नमस्कारः इयमत्र गायत्री अद्य अहम् एकस्मिन् विशिष्टे स्थाने अस्मि त्रिशूरस्थे इरिञ्जालकुडा समीपे चेम्मण्डा नामक स्थाने विद्यमानस्य कस्यचित् सुब्रह्मण्यस्वामी मन्दिरस्य समीपे अस्मि अहम् एतत् मन्दिरम् अतीव पुरातनं मन्दिरमस्ति अत्र आगमने सति अहम् अतीव विस्मिता भवामि किमर्थम् इति चेत् अत्र मन्दिरस्य पुरतः एव किञ्चन संस्कृतपठनपाठन गवेषणकेन्द्रमस्ति शारदागुरुकुलं नामकम् एतत् स्थानं ग्रामस्यास्य वैशिष्ट्यं महिमां च वर्धयति एवं च अनेन सह अस्माकं मनस्तुष्टिपोषकम् एकं विशिष्टं कार्यं वर्तते अत्र न केवलं सुब्रह्मण्यस्य अपितु भगवता दामोदरस्य वृन्दावनमिव शोभमाना काचित् मनोहरा गोशाला अपि वर्तते आगच्छन्तु तत्र गत्वा पश्यामः शीतलु अत्र पश्यतु अञ्जु पश्यन्तु तत्र शृङ्गमूले स्थिता ब्रह्मा शृङ्गमध्ये तु केशवः सर्वदेवास्थिता देहम् सर्वदेवमयी हि गौः एवं सकलगुणगणविभूषिता देवैः प्रियङ्करा सर्वाङ्गैः चैतन्यप्रधायिनी च भवति धेनुः धेनोः परिपालनं मातृपालनमिव कल्पयामः वयं भारतीयाः अत्र अनेकानां जननीनां संरक्षणशाला वर्तते इयं गोशाला ഇവിടെ ഉണ്ടായിരുന്നവരാ വരക്കാ ഇവിടെ അല്ല വീട്ടില് ഇതിൽ പരിചയ പറഞ്ഞ രണ്ടാൾക്കാരും ഒന്ന് സുരേഷ് ഗോപി അത് സുരേഷ് ഗോപിയാ സർവേ അനസഫലം പ്രതീക്ഷമാണ് അത്ര തിഷ്ടന്തി സമാപ്തം ശൃണ്ണന്തു മിത്രാണി വിദേശേഷു ഉന്നതസ്ഥാനേഷു വിരാജമാനാഹ ജനാഹ ധനം ദത്വാ गोभिः साकं समययापनं कुर्वन्ति किमर्थम् इति भवन्तः चिन्तितवन्तः वा आधुनिकवैज्ञानिकाः वदन्ति यदा वयं गोभिः साकं समययापनं कुर्मः तेषाम् आलिङ्गनं कुर्मः तदानीम् अस्माकं मानसिक उल्लासस्य हार्मोन्स् वर्धयति इति चिन्तयन्तु कथमस्ति अस्माकं भारतीयसंस्कृतिः अस्माकं पूर्विकाः पूर्वमेव एतत् सर्वम् उक्तवन्तः अत्र आगच्छन्तः वयमपि एवमेव मानसिकसुखम् अनुभवामः वयमपि अस्याः परम्परायाः भागं भवेमः इत्युक्त्वा मया विरम्यते जयतु भारतं जयतु संस्कृतम्